रम्यपरायणं पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलं दैवतं देवतानां च भूतानां यो व्यवस्थिता यतः सर्वाणि भूतानि भवत्यादि युगागमे यस्मिन् च प्रलयं यान्ति पुनरेवायुगक्षये तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रं मे शृण्वपापभयापहम् यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये ऋषिर्नाम्नां सहस्रस्य वेदव्यासो महामुनिः चन्द्रोऽनुष्टप्तदा देवो भगवान् देवकीसुतः अमृतां शुद्धो बीजं शक्ये देवकीनन्दनः त्रिसामा हृदयं तस्य शान्तर्थे विनियोजते विष्णुं जिष्णुं महाविष्णुं प्रभविष्णुं महेश्वरम् अनेकरूपदैत्यान्तं नमामि पुरुषोत्तमम् अस्य श्रीविष्णो दिव्यसहस्रनामस्तोत्रमहामन्त्रस्य श्रीवेदव्यासो भगवान् ऋषिः अनुष्टुप् श्रीमहाविष्णु परमात्मा श्रीमन्नारायणो देवता अमृतां शोद्भवो भानुरिति बीजं देवकी नन्दन सृष्टेति शक्तिः उद्भवं शोभनो देव इति परमो मन्त्रः शङ्खं चक्रीति कीलकम्